गोविंदाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः ओम प्रद्युम्नाय नमः वृद्धाय नमः पुरुषोत्तमाय नमः दौक्षिजाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय उभयेन्द्राय नमः हरे नमः श्रीकृष्णाय नमः श्रीकृष्ण परब्रह्मणे नमः नक्षत्र वासने చూసి వెనకకు వేసుకుందాం ఉత్తేష్టంతో భూతవిశాచాః ఏతే భూమిపాలకాః ఏతేషాం విరోధేన బ్రహ్మకర్మః సమారభే పృథ్వీలోకాః దీర్ఘోష్ణాదృత సంచధారయామాం దేవీ పవిత్రం కురుశాసనం నక్షత్రం ओम मेरो पृष्ठऋषि सुतलचिन्दहासने विनियोगहानन्तासनाय नमः विमलासनाय नमः योगासनाय नमः पद्मासनाय नमः अथ प्राणानाय प्राणायाम चेति ओम भूः ओम भुवः ओम सुवः ओम महः ओम जनः ओम तपः ओम सत्यमुत्तरितोर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम आपो जलसमृतम्